ಆ ಆ सौन्दर्यलहरी कर्त्रे सर्वमङ्गलदायिने शङ्कराचार्यवर्याय यतिराजाय ते नमः। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यं हरिहरविरञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्या प्रभवति। तनीयां सम्पांसुं तव चरण पङ्केरुहभवं विरञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुभ्यैनं भजति वसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहरद्वीप नगरी जडानां चैतन्यस्तभकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दृष्ट्वा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभेत्य भिनय। भयत्रातुं धातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणामेव निपुणो। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पुष्पं मौर्वी मधुकरमही पञ्च विशिखा वसन्तः सामन्तो मलय मरो दायोदनरथः। तताप्येकः सर्वं हिमगिरिसुते कामपि कृपाम्
अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीधामा करिकलभकुम्भस्तननता परीक्षाणामध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशं स्रणमपि ददानां करतलैः पुरस्तादास्तां न पुरमथितु राहो पुरुषिका सुधासिन्धोर्मध्ये विटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्क निलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुत माकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगिलितैः प्रपञ्चं सिञ्चन्ते पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमद्दुष्टमलयम् स्वमात्मानं कृत्वा स्वपिशि कुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भानमभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाशत्रिवलयः त्रिरेकाभिः सार्धं तव शरणकोणा परिणिताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितं कवीन्द्राकल्पन्थे कथमपि विरञ्चि प्रभृतयः यदा लौकत्सुख्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापम् अपि गिरिशसायुज्य पदवीं नरं मर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धा कुचकलशविस्रस्त सिचयाः हठात्तृट्यत्काञ्चो विगिलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसकमधिकः पञ्चाशदुदके हुताशे द्वाषष्टि चतुरधिक पञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि चतुष्षष्टिरिति ये मयूखस्तेषामप्युपरि तव पदाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमुकुटां वरत्तमालां
स्फटिकघटिका पुस्तककरा स्रकन्नत्वा नत्वा कथमिव सतां सन्निधदते मधुक्षीराद्राक्षा मधुरिव मधुरिणाः पणितया कवीन्द्राणाञ्चेतः कमलवनबालात् पुरजीं भजन्ते यः सन्तः कतिचिदुर्णामेव भवतीं विरञ्ची प्रेयस्या तरुणतरशृङ्गार लहरी गभीराभिर्वाग्भिर्विधिदति सतां रञ्जनमयमी सवित्रीर्भिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सचिन्तयन्ति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोद मधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणमणिमग्नां स्मरति यः भवन्तस्य त्रस्याद्वहनहरिण शालीननयना सहर्वश्यावश्या कति न गीर्वाणगणिकः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य दधदो हरार्थं ध्यायेद्यो हरमहर्षिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघुः त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरण कुरु माम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयी निषण्णाषण्णामप्युपरि कमलानां तव कला महापद्माटव्यां मृदितमलमायेन मनसा महान्तत्पश्यन्तो धरति परमाह्लाद लहरी भवानि त्वं दासे मयि वितरदृष्टिं सकुरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमतियः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमुकुटनीराजितपदां त्वया ऋत्वा मामं वपुरपरितृप्तेन मनसा शरीरार्थं शुम्भा परमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं
कुचाभ्यामानम्रं कुटिलशशिचूडाल मुकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि परीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां मे देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता हेते शश्वत्मुकलितकरोत्तं समुकुटाः विरञ्चिः पञ्चत्वं रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्रे माहेन्द्रे विततिरपि सम्मीलतदृशा महासंसारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादाक्षिण्यः क्रमणमशनाद्याहुति विधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजया मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमुखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कारकलना न शम्भोस्तन्मूलं तव जननि ताटङ्क महिमा किरीटं वैरञ्चं परिहर पुरः कैटभविदः कठोरे कोठीरे स्खलसि जैजम्भारि मकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः प्रणितभिर्घ्रणिभिरणिमाध्याभिरभितो निषेमे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रणयतो महासंवर्ताग्निर्विरचयति नीराजन विधिं चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिप्रसवर तन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षतितलमवाते तरदिदं शिवशक्तिः कामाक्षतिरथरविषेत किरणः स्मरोऽहं सशक्र तदनु च परामार हरयः
अमीरुल्लेखाभित्रिसभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनः निधायैके नित्ये निरवधि महाभोग रसिका भजन्ति त्वां चिन्तामणिगण गुणनिबद्धाक्षमलया शिवाग्नौ जुह्वानां सुरभिकृतदाराहुतिशतैः शरीरत्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नमात्मानमनघम् अतः शेषशेषित्ययमभयसा धारणतया स्थितः सम्बन्धो वां समरसपरानन्द परयोः मनस्त्वं व्योमत्वं मरदसि मरुत्सारथरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितो विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परिचिता यमाराध्यन् भक्त्या रविशशिशची नाम विषये निरालोके लोके निवसति हि भालोक भुवने विशद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमाना व्यवसिताम् ययो कान्त्या यान्त्या शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महता मानसचरम् यदालापादष्टादशगुणित विद्यापरिणितिः यदा दत्ते दोषाद् गुणमखिलमभ्यपय इव तव स्वादिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तं जननि महतिं त्वां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शशिरमुपचारं रचयति तटित्वन्तं शक्त्यातिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्नाभरणपर्णेन्द्रेन्द्रधनुषम् तव श्यामं मोघं कमपि मणिपूरैकशरणं निषेवे वर्षं तं हरिमीरतप्तं त्रिभुवनं तवाधारे मूले
समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डव नटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां यज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे याच्छामां याच्छरुणशबलं चन्द्रशकलं धनुष्यो नासीरं किमति नः निबध्नाति धिषणाम् धुनोतु द्वान्तं न तुलितं दलितेन्दीवरवनं घनस्निग्धश्लग्नं निकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनवाटे विटपिनाम् तनोतु क्षेमं नः तव वदन सौन्दर्य लहरी परिवाहस्रोतः सरणिरिव सेमन्तसरणी वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरा द्विषार्बन्धैर्बन्धीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभसश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्चल्क रुचिरे सुगन्धौ माद्यन्ते स्वरदन चक्षुर्मधुलिह ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मितः सुधालेपस्यूते परिणमतिराकाहि मकरः भ्रुवोर्भुग्ने किञ्चित् भुवनभयभङ्गव्यसनने त्वदीये नेत्राभ्यां मधुकरुरुचिभ्यां रतगुणम् धनुर्मन्ये सेवेतरकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्सूते सव्यं तव नयनमार्कात्मकतया त्रिया वामं ते सृजत रजनीयाय कतया तृतीया ते दृष्टिः दरदलितहेमाम्ब जरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तत्तन्नामा व्यवहरणयोग्य विजयते
कवीना सन्दर्भस्तबकमकरन्दैक रसिकं कटाक्षावाक्व्याक्षेप्य भ्रमर कलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसस्वाद तरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गाराध्रा तदितरचने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीतां सरसिरुहसौभाग्यजननी सुखीषु स्मेराते मयि जननि दृष्टि सकुरुणा गते कर्णाभ्यर्णं गुरुत इव पक्ष्माणि ददति पुराम्बे तुश्चित्रप्रशरम रसाविद्रावणफले इमे नेत्रे गोत्राधरि धरपतकितोलोत्तंस कलिके तवा कर्णाकृष्टस्मरशरविसलासं विलासं कलयतः विभक्तत्रैवर्ण्यं यतिकरितलीलाञ्जनतया विभाति त्वन्वेतत्रयी ततयमिदमीशानदयिते पुनः सृष्टं देवान् द्रुहिण हरिरुद्रानुपरता रजसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधेन हृदये दयामित्रे नेत्रे अरुणधवलश्याम रुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवमं त्रयाणां तीर्थानाम् उपनयसि सम्भेद मनघम् निमेषे निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्य चकिता निरीयन्ते तोये नियतमनिमेषाशफरिकः इयं च श्रीबद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाध्राघीयस्या दरिदलितनीलोत्पलरुचा दवीयां संदीनस्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः
अरालं ते पालियुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धान धिषणाम् स्फुरद्गण्डाभोगप्रतिफलित ताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदमन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथव रथमके मर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्ति अमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचरुकाभ्यां विरलम् चमत्काराश्लाघा चलितशिरसः कुण्डलगणो जणत्कारैस्तारै प्रतिवचनमाचष्ट इव ते असौ नासावंश तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ता शशिरकरनिःश्वासगलितं समृद्ध्यायुक्ता संबहिरपि च मुक्ता मणिधरा प्रकृत्या रक्ताय तव सुदतिदन्तच्छेदरुचे प्रवक्षे सादृश्यं जनयतु फलं निद्रमलता न बिम्बं तद्बिम्ब नरागादरुणितं तुलामध्यारोढं कथमिमविलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामासीत् अतिरसतया चुञ्चुजडिमा हतस्ते शीतांशो अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं प्रत्युं गुणकणकथाम्रेडजनपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छविमयी सरस्वत्या मूर्ते परिणमति माणिक्य वपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैकवचभिः निवृत्तेश्चण्डाशु त्रिपुरहरनिर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदन ताम्बूलकबला विपञ्चा गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीये माधुर्ये अपलपत पिततन्त्रीकलरमां निजां वीणां वाणीं निचुलयति चोलेन निभृतं
कराग्रेण सृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया कराग्राहं शम्भो मुकुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव चुबकमौपम्य रहितम् भुजश्लेषा नित्यं पुरदमहितुं कण्टकवती तव ग्रीवाधत्ते मुखकमलनालाश्रयमियम् स्वतः श्वेताकाला गर्भहलजम्भाल मलिना मृणालीलालित्यं महति यददोहार लतिका कलेरेकास्त्रिस्रो गतिगिमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुर नागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमानैव ते मृणालीमृद्वीनां तव चरण भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदने न केभ्यः सन्त्रस्यन् प्रथममतनान्दन्दकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नकानामुद्योतै नवनलिनरागं विहसतां कराणां ते कान्तिं कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मीचरणतललाक्षार सचणम् समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दौ नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरमदनक्रौञ्च दलनौ वहन्त्यम्बस्तम्बेर मदन जनकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बादररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारा परिवहति सारस्वतमिव दयावत्या दत्तं द्रविड शिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हर क्रोधज्वालावलिभिर्वलीडेन वपुषा गभीरे तैनाभिः
सरसि कृतसङ्गो मनसि जः समुत्थस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालीन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमर्धादन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं व्योमः प्रविशदिव नाभिकुहरणी स्थिरो गङ्गावर्तस्तनमुकल रोमावलिलता कलावारं कुण्डं कुसुम शरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशयनां विजयते क्षीणस्य स्तनतटभरेण क्लमजुषो न मुन्मो तेर्नारीतिलकशनकैस्तृट्यतैव शिरं ते मध्यस्य तृडिततटनीतिरतरुणा समावस्थास्ते नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्य तटघटित कूर्पासबिधरो कशन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमितवलग्नं तनुभुवा त्रिधानद्धं देवी त्रिबलवल्लिभिरीव गुरुत्वं विस्तारं क्षतिधरपतिः पार्वती निजात् निताम्बादाचिद्यत्वयि हरणरूपेण निधदे हतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बः प्राग्भारस्तगयति लघुत्वं नियति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामारुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां प्रत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकलिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भं गिरिसुते निशङ्गौ जङ्घेते विषमविशको बाणमकृत यदग्रे दृश्यन्ते दशशरफलापादयुगले नखघ्रच्छद्मानस्फुर सुरमुकुटशाणैकनिशिताः श्रुतीनां मूर्धानौ दधति तव यौशेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटनी ययोर्लाक्षा लक्ष्मी अरुणहरिचूडा मणिरुचिः नमो माकं भ्रूमौ नयनरमणीयाय पदयोः
तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यन्तं यदभिहननाय स्पृहयुते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमतवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमन्मूलितवता तुलाकोटिक्वाणी किलिकिलितमीशान रिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समहीनां सरोजं तत्पादौ जननि जयतश्चित्रमिह किं पदं ते कीर्तीनां प्रपदमपदं देवि विपुदां कथं नीतं सद्भिः कठिनकमठीकरपरतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायानस्त्यं दशदिदयमानेन मनसा नकैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतैव ते चण्डी चरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रां श्रियमनिशमनाय ददतो ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तभकुसभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासा क्रीडा परिचयमिमारब्ध मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता छलादाचक्षाणां चरणकमलं चारु चरिते गतास्ते मञ्चत्वं द्रुहिणः हरिरुद्रेश्वरभृतः शिवस्वच्छाछाया घटितकपटप्रच्छदनपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धि कुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शरीशाभाचित्ते दृशदु फलशोभाकुचतटे भ्रशं तन्वी मध्ये प्रतुरुरसि रसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरे मरकतकरण्डं
मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निभडयति नूनं तव कृते पुरारातेरन्तः पुरमसि तत स्वच्छचरणयो सपर्यामर्यादा तरलकरणानां सुलभा तथा हेते नीता शतमुखमुखा सिद्धि मतुला तव द्वारोपान्तस्तिभिरणिमाद्याभिरमरा कलत्रं मैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनैः महादेवं हित्वा तव सती कुसती नाम चरमे कुचाभ्यामासङ्गः कुरव कतरोरुप्य सुलभः गिरामाहुर्देवी द्रुहिण ग्रहिणीमागमविदो हरे पत्नी स्पद्मां हरस अचरी मुद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महेशी कदा काले मात कथय कलितालक्तरसकम् पिबेयं विद्यार्थी तव चरणनीर्णे जनजलम् प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा दत्ते वाणी मुख कमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिस्नपत्नो विहरते रते पातिव्रत्यं शिथलयति रम्येण वपुषा चिरं जीवन्मेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपजल वैरर्घ्यरचना स्वकीर्येरम्भोभिः सलिलनिधि सौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरयम् त्वदीया वाग्भिर्भिः तव जननि वाचां स्तुतिरयम् या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः इति सौन्दर्यलहरी स्तोत्रं सम्पूर्णम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते वन्दे वाञ्छितलाभया चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं ಯಶಸ್ವಿನೀಂ. ಜಗಜ್ಜನನಿ ದುರ್ಗಾದೇವಿಯ ಮೊದಲನೇ ಸ್ವರೂಪವನ್ನು ಶೈಲಪುತ್ರಿ ಎಂದು ತಿಳಿಯಲಾಗುತ್ತದೆ. ಹಿಮವಂತ ರಾಜನ
ಹಿಮವಂತನಲ್ಲಿ ಪುತ್ರಿಯಾಗಿ ಅವತರಿಸಿದ ಕಾರಣ ಈ ಶೈಲಪುತ್ರಿ ಎಂಬ ಹೆಸರಾಯಿತು. ವೃಷಭವಾಹನೆಯಾದ ಇವಳು ಬಲಗೈಯಲ್ಲಿ ತ್ರಿಶೂಲ ಮತ್ತು ಎಡಗೈಯಲ್ಲಿ ಕಮಲಪುಷ್ಪವನ್ನು ಹೊಂದಿದ್ದಾಳೆ. ಇವಳು ನವದುರ್ಗೆಯರಲ್ಲಿ ಮೊದಲನೆಯವಳಾಗಿದ್ದಾಳೆ.